श्रीमन्नारायणीयं दशकं 81 स्निग्धां मुग्धां सततमपि तां लालयन् सत्यभामां यातो भूयः सह खलु तया याज्ञसेनी विवाहम् पार्थप्रीत्यै पुनरपि मनाग् आस्थितो हस्तिपुर्यां शक्रप्रस्थं पुरमपि विभो संविधाय गतो भद्रां भद्रां भवदवरजां कौरवेनार्त्यमानां त्वद्वाचाताम् अपहृतगुहनाम् अस्करी शक्रसूनुः तत्तक्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः तत्र क्रीडन् अपि च यमुना कूलदृष्टां गृहीत्वा तां काळिन्दीं नगरमगमः काण्डव प्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जहृषे मित्रविन्दामवन्ती सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्धनां तां बद्ध्वा सप्तापि च वृषवरान् सप्तमूर्तिर्निमेषात् भद्रां नाम प्रदतु रतते देवसन्धर्दनाद्याः तत्सोधर्या वरद भवतः सापि पैतृष्वसेयी पार्थाद्यैरपि अकृतलवनं तोयमात्राभिलक्ष्यं लक्ष्यं चित्वा शपरमवृता लक्ष्मणां मद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोदत्वं सुरपतिगिरा भौमदुश्चेष्टितानि विस्मृतायातं पक्षिप्रवरमधिरूढस्त्वमघमो वहन्नङ्गे भामा मुपवनमिवारातिभवनं विपिन्दन् दुर्गानि क्रीडितपृतना शोणितरसैः पुरं तावत् प्राग्ज्योतिषमकुरुता शोणितपुरम् मुरस्त्वां पञ्चास्यो जलति वनमध्यादुदपतत् सचक्रे चक्रेण प्रदलितशिरा मंशु भवता चतुर्दन्तैर्तन्ता बलपतिभिरिन्धानसमरं रताङ्गेन चित्वा नरगमकरोऽस्तीर्णनरकम् स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजं चैकं दत्त्वा प्रजगयितनाकान् निजपुरीं कलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणाम् अपि च धनराशिञ्च विपुलम् भौमापाहृतकुण्डलं तददितेर्दातुं प्रयातो दिवं चक्राद्यैर्महितः समं दयितया त्युस्त्रिषु दत्तह्रिया हृत्वा कल्पतरुं वृषाभिपतितं जित्वेन्द्रमभ्यागमः तत्तु श्रीमददोष ईदृश इति व्याख्यातुमेव कृता कल्पद्रुं सत्यभामा भवनभुवि सृजन् द्व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यघारं पिहित बहुवपुर्लीलयन् केलिभेदैः आश्चर्यान्नारदा लोकितविवितगतिः तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश दश तनयान्
पाहि वादालयेश श्री हरये नमः श्री पोन्नु गुरुवायूरप्पने शरणं श्री चोट्टानिक्करै भगवती अम्मये शरणं आनंद चिन्मयने शरणं नारायण अखिल गुरु भगवन्नमस्ते सर्वत्र गोविंद नाम संकीर्तनं गोविंद गोविंद।